सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। दानं। कश्चन राजा स्वस्य गुरोः माहात्म्यं श्लाघमानः सहर्षं गुरवे दुकूलवस्त्राणि उपायनत्वेन समर्पितवान्। अनेन प्रमुदितः गुरुः तानि वस्त्राणि परिगृह्य गृहं प्रति प्रस्थितवान्। मध्ये मार्गं तेन कश्चन भिक्षुकः दृष्टः। तस्य निर्गतिकावस्थायाः दर्शनात् गुरोः मनसि महती करुणा उत्पन्ना। अतः सः स्वनिकटे स्थितानि राज्ञा दत्तानि वस्त्राणि तस्मै दत्त्वा अग्रे गतवान्। परेध्यवि तेनैव मार्गेण गच्छन् राजा गुरवे उपायनीकृतानि दुकूलवस्त्राणि भिक्षुकेण परिधृतानि दृष्टवान्। मया यत् गुरवे दत्तं तत् भिक्षुकस्य शरीरे दृश्यते। एतस्य तात्पर्यं यत् मया दत्तं गुरुः भिक्षुकाय दत्तवान् इति। एतेन गुरुः मम अपमानं कृतवान् इव इति चिन्तयन् सः अतीव क्रुद्धः सञ्जातः। कतिपयदिनानाम् अनन्तरं राजा गुरवे उपायनत्वेन सुवर्णकङ्कणं प्रदत्तवान्। गुरुः तत् सुवर्णकङ्कणं स्वीकृत्य आस्थानात् तु निर्गतः। तेन ज्ञातं यत् राजास्थानस्य उद्योगी कश्चित् पुत्र्याः विवाहं कर्तुं क्लेशम् अनुभवति इति। अतः सः तत् सुवर्णकङ्कणं राजास्थानस्य उद्योगिने अयच्छत्। एतं विषयं ज्ञात्वा राजा गुरुम् आहूय अवदत्, भवद्विषयिण्या गौरवभावनया मया भवते उपायनानि दत्तानि, किन्तु भवान् तानि यथेष्टम् अन्येभ्यः वितरन् अस्ति। किम् एतत् उचितम् इति। तदा गुरुः अवदत्, राजन्, दानं नाम प्रदत्तस्य वस्तुनः धनस्य वा सम्पूर्णतया स्वामित्वत्यागस्य अङ्गीकारः। परन्तु अधुनापि कृतस्य दानस्य विषयं स्मरन् भवान् तद्विषये मां पृच्छन्नस्ति इत्यस्य अयमेव अर्थः यत् इदानीमपि तद्वस्तु आत्मनः एव इति भवान् भावयन् अस्ति इति। एवं तर्हि भवान् दानफलं न प्राप्स्यति। अस्तु, तावत् भवान् पृच्छन्नस्ति इत्यतः वदामि। वस्तुतः भवता मह्यं प्रदत्तानां वस्तूनाम् आवश्यकता मम यावत् स्यात् ततोपि अधिकं तेषाम् एव अस्ति। अतः एव अहं तानि वस्तूनि तेभ्यः दत्तवान् अस्मि। अनेन भवन्तं प्रति धिक्कारः प्रकटनीयः इति तु मम उद्देशः नास्ति इति। गुरोः प्रभावजनकवचोभिः राजा स्वदोषं विज्ञाय गुरुं क्षमां प्रार्थयत दानस्य महत्तां च अजानात्।